हरि ओम। ओम ध्येयं सदा परिभवग्नमभीष्टदोहं गीतास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमो नमः। प्रोफेसर अनिता स्वामी शोध संस्थानं नवदेहली द्वारा आयोजितायाः एक दिवसीयायाः राष्ट्रीयसङ्गोष्ठ्याः अवसरेऽस्मिन् अहम् अस्मि गोपालकृष्णमिश्रः, गान्धीनगरे विश्वविद्यालयस्य संस्कृतविभागस्य शोधच्छात्रः अस्मि। अत्र विषयः अस्ति भारतीयज्ञानपरम्परा के विविधतायां। तस्मिन् मम विषयः अस्ति भारतीयज्ञानपरम्परायां योगविद्याविषयः। भारतीयज्ञानपरम्परां पश्यामश्चेत् तु भारतीयज्ञानपरम्परा अस्ति आकाश इव विस्तृता अस्ति, तथैव समुद्र इव विस्तीर्णा अस्ति, गभीरा अस्ति। अत्र नामज्ञानविज्ञानयोः अबाधरूपेण अत्र गतिः दृश्यते। यथा ज्ञानमध्ये आगच्छामः, ज्ञानं किं? पूर्वम् एकं पदच्छेदं कृत्वा एकं वदामि, अनन्तरं उपरि आगच्छामि। ज्ञानं किं? तर्हि कोशे यदा वयं पश्यामः तत्र लिखितमस्ति मोक्षधीर्ज्ञानम् अन्यत्र विज्ञानं शिल्पशास्त्रयोः। नाम ज्ञानं किमस्ति? मोक्षे अस्माकं या बुद्धिः अस्ति, या बुद्धिः प्रवृत्ता भवति, तदेव ज्ञानमस्ति। तर्हि अस्माकं भारतीयज्ञानपरम्परायां तु मोक्षं प्रति तत्र बहवः नियमाः वर्णिताः सन्ति। यतोहि जनस्य अस्य परमलक्ष्यं तदेव अस्ति मोक्षः। अन्य विभिन्नेषु शास्त्रेषु तस्य विभिन्नानि नामानि सन्ति, किन्तु लक्ष्यं तु तदेव, कथनं तदेव। इदानीं भारतीयपरम्परायां पश्यामश्चेत् तस्मिन् पदद्वयं भवति परपर। प्रथमपरस्य अर्थः भवति इत्युक्ते अन्यः, अदर्। तथैव द्वितीयः पर इति भवति, तस्य भवति योगः। नाम अन्यैः साकं तत्र सम्बन्धः, तस्य कनेक्ट्स् टु अदर्। नाम या परम्परा इत्युक्ते अबाधगतिना चलति, तत्र तस्मिन् कदापि बाधा न भवति। यदा या कापि परम्परा आरम्भः भवति, तस्याः शमनं न भवति। तथैव अस्माकं भारतीयपरम्परा अस्ति। तस्मिन् योगविद्यायां पश्यामश्चेत् महर्षिणा पतञ्जलिना तत्र योगशास्त्रे किमस्ति? योगानुशासनं। तस्मिन् योगस्य त्रयः धातवः उक्ताः, तस्मिन्नपि युजिर्योगे युजसंयमने युजसमाधौ च। तस्मिन् मुख्यरूपेण यदा अथ योगानुशासनमिति तत्र वदन्ति, तदा वदन्ति यत् युजसमाधौ अत्र अस्य चिन्तनं करणीयं। तर्हि अनन्तरम् अस्ति पदम् अत्र विद्या। विद्यते असौ सा विद्या। तर्हि विद्या मध्ये विद्यात् अनन्तरं तस्मिन्नेव ज्ञानं कोशेषु पश्यामश्चेत् ज्ञानं तत्तु मोक्षधीः इति तत्र वर्णयन्ति। अस्मिन् सन्दर्भे उक्तमस्ति परमोत्तमपुरुषार्थसाधिनीभूता विद्या ब्रह्मज्ञानरूपा इति। नाम तर्हि तत्रैव सर्वोत्तमसाधनस्य विषये एव अत्र वदति। योगशास्त्रेण कथं सम्बद्धः विद्यायाः? तर्हि तदर्थमेव उक्तमस्ति प्रणवाद्यां जपेद् विद्यां मायाद्यां वा जपेत् सुधीः। तु अनेन आधारेण तत्र प्रणवविद्या, तस्य वाचकः प्रणवः, ईश्वरस्य वाचकः प्रणवः इति वदन्ति। अनन्तरं ते विभिन्नानि साधनानि यतोहि योगशास्त्रे वर्णितानि सन्ति। तत्र येषां यथा सौविध्यं, यथा ते सौकर्यं तेषाम् अस्ति, ते तथानुगुणं कर्तुं शक्नुवन्ति, न यथाभिमध्यानात् वा। तर्हि यस्य यदि कस्यापि ध्यानं कर्तापि ते योगं कर्तुं शक्नुवन्ति। तथैव अनन्तरं ये
सर्वतः सामान्याः जनाः भवन्ति तेषां कृते तत्र अष्टाङ्गयोगस्य तत्र महर्षिणा पतञ्जलिना तत्र वर्णनं कृतमस्ति। शास्त्र यथा अस्य कार्यक्रमस्य ये अध्यक्षाः वर्तन्ते प्रोफेसर रामनाथ झा महोदयाः गुरुवर्याः ते उक्तवन्तः एव अष्टादशविध शास्त्राणि यानि सन्ति तस्मिन् विषये चर्चा भवेत्। तु तस्मिन् कथम् अत्र आगच्छति योगविद्या इति ततः पूर्वं तेषाम् अहम् एकवारं तदेव पश्यन् आसं नाम स्वीकरोमि। अङ्गानि वेदाश्चत्वारो मीमांसा न्यायविस्तरः धर्मशास्त्रं पुराणं च विद्या हेताश्चतुर्दश। नाम वेदाः चत्वारः वेदाः तथा च चतुर्णां वेदानां या षडङ्गानि सन्ति तु ते अनन्तरं मीमांसा न्यायः धर्मशास्त्रं पुराणं च एताः चतुर्दश विद्याः भवन्ति। तस्मिन्नपि यदि आयुर्वेदो धनुर्वेदो गन्धर्वश्चेति ते त्रयः अर्थशास्त्रं चतुर्थं च विद्या ह्यष्टादशैव ताः। तर्हि एताः अष्टादश विद्याः उक्ताः। अस्मिन् योगशास्त्रस्य कुत्र उल्लेखः इति वयं पश्यामश्चेत् धर्मशास्त्रं यत् आगच्छति तस्मिन्नपि कर्तुं शक्नुमः। इतोपि आयुर्वेदशास्त्रम् आगच्छति तस्मिन्नपि कर्तुं शक्नुमः। यतोहि वैदिकसाहित्ये अपि वर्णनं सर्वत्र प्रायः प्रचुरतया तत्र योगशास्त्रस्य लभते। नाम उपनिषत्सु तत्र तु उपनिषद्विद्या इति नाम्ना योगविद्या इत्यादयः तत्र नामानि सन्ति उपनिषदः तत्र वर्णनं प्रायः अस्ति एव। आयुर्वेदशास्त्रे कथं तदर्थम् उक्तमपि अस्ति प्रसन्नात्मेन्द्रिय मनः स्वस्थः इत्यभिधीयते। तर्हि यः प्रसन्न वदनः भवति नाम न केवलं बहिष्ठात् अपि तु अन्तस्तात् अपि प्रसन्नः भवति यस्य इन्द्रिय आत्मा मनः च स्वस्थः भवन्ति ते तस्य एव संज्ञा स्वस्थः इत्यस्य भवति। वेदान्तशास्त्रेपि यथा तत्र उक्तमस्ति नित्यादीनां बुद्धिशुद्धिः परं प्रयोजनम् उपासनानां तु चित्तैकाग्र्यं। तर्हि योगदर्शनस्तत्र यथा ध्यानात् वा इति उक्तवन्तः तेन माध्यमेन उपासनां कृत्वा ध्यानं कृत्वा तत्र चित्रैकाग्र्यं भवति न। यतो तदर्थमेव उक्तमस्ति योगचित्तवृत्ति निरोधः योगस्तु चित्तवृत्तीनां निरोधः भवति। इदानीं योग वैदिकसाहित्ये एव वयं पूर्वम् आरम्भं पश्यामः कथं तत्र भवति। तु योगशास्त्रे यथा तत्र प्रत्येकता ध्यानम् इति उक्तमस्ति। ध्यानं कृत्वा तस्मिन् देशे ध्येयालम्बनस्य प्रत्ययस्यैकतानता सदृशः प्रवाहः प्रत्ययान्तरेण परामृष्टो ध्यानम् इत्यनेन ध्यानविषये तत्र लिखितमस्ति। योगस्य एकः अङ्गः अस्ति अष्टसु अङ्गेषु ध्यानं कृत्वा सर्वेपि तत्र यत् लक्ष्यमस्ति ज्ञानपरम्परायाः स्यात् तत् प्राप्नुवन्ति। मुख्योपनिषत्सु पश्यामश्चेत् कठोपनिषदि वर्णितमस्ति तां योगमिति मन्यन्ते स्थिरमिन्द्रियधारणाम् अप्रमत्तस्तथा भवति योगो हि प्रवाप्येयौ। नाम तत्र यदा मनसा सह पञ्च ज्ञानेन्द्रियाणि बुद्धिः च सम्यक् रूपेण अवतिष्ठन्ते तदा तत्र सा या अवस्था भवति सा अवस्था योगस्य अवस्था इति वक्तुं शक्नुमः। तदर्थमेव अग्रेपि उक्तम् अस्ति विद्यामेतां योगविधिं च कृत्स्नं ब्रह्म प्राप्तो विरजो भूत् मृत्युरन्योप्येवं यो विदध्यात्ममेव। नाम सम्यक् प्रकारेण योगविद्यां तत्र योगविधिना कृत्वा योगविधिं कृत्वा एव वयं तत्र ब्रह्मणः यत् अस्ति अस्माकं परमं लक्ष्यं तत् प्राप्तुं शक्नुमः। तदर्थं तस्य वातावरणं कीदृशं स्यात् कथं तत्र ध्यानं योगं कर्तुं शक्नुमः योगस्य वातावरणं कीदृशं स्यात् तदर्थं तत्र वदन्ति समे शुचौ शर्करावह्निबालुका विवर्जिते शब्दजलाश्रयादिभिः मनोनुकूले न तु चक्षुपीडने गुहानिवाताश्रयणे प्रयुज्येत्। नाम यत्र तथा वातावरणं कीदृशं स्यात् न तस्मिन् पवित्रता स्यात् सम्यक् वातावरणं स्यात् पवित्रता स्यात् शर्करावह्निबालुकादि विवर्जितं वातावरणं स्यात्। तु एवं प्रकारेण वयं यदा ध्यानं कुर्मः योगं कुर्मः एवं प्रकारेण योगशास्त्रेषु तत्र वर्णितमस्ति। इतोपि तत्र वर्णितमस्ति मनसो निग्रहयात् तमभयं सर्वयोगिनां दुःखक्षयः प्रबोधश्चाप्यक्षया शान्तिरेव च। योगस्य तत्र वर्णनं
किमर्थं कृतं का आवश्यकता तस्य तदर्थमेव उक्तमस्ति मनसः निग्रहः। यदि योगशास्त्रस्य तत्र तुङ्गमेव अस्ति। श्रीमद्भगवद्गीतायाम् उक्तमपि अस्ति मनः एव मनुष्याणां कारणं भवन्ति चेत्, तर्हि तदर्थमेव योगस्य आवश्यकता। इतोपि एवमेव वैदिकसाहित्येषु विविधेषु तु बहुत्र लभ्यते, किन्तु अनन्तरं वयं श्रीमद्भगवद्गीतायां आगच्छामः चेत् तत्रापि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यौ समो भूत्वा समत्वं योग उच्यते। नाम यः समत्वस्थितिः भवति सा स्थितिः भवति। लाभहानि जीवनमरणं न इत्यादिकं यस्मिन् तस्य भवति समावस्था न सुखी भवति तथापि तस्य तथैव व्यवहारः, दुःखी भवति तथापि तथैव व्यवहारः भवति तस्य। सा एव योग सा स्थितिः एव योगस्थितिः उच्यते। इतोपि एकम् अग्रे वर्णयन्ति बुद्धियुक्तो जहाति उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। नाम अस्माकं कर्मसु या कुशलः अस्ति तत्सा योगम् इति वक्तुं शक्नुमः इति श्रीमद्भगवद्गीतायां वर्णनमस्ति। यतः अस्माकं कार्यं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। नाम कर्मणि एव अधिकारः, तस्य फलेषु नास्ति। अतः वयं कर्म कुर्मः। कीदृशं कर्म कुर्मः तदर्थम् ईशावास्योपनिषदः वयम् उदाहरणानि द्रष्टुं शक्नुमः। ईशावास्यमिदं सर्वं यदि जगत्यां जगत् तेन त्यक्तेन भूम्यः मा कस्य धनं। तथैव अग्रदीयमन्त्रे तत् सर्वम् एतत् बोधयन्ति। अग्रे वयम् आगच्छामः चेत् तत्र वदन्ति उद्धरेदात्मनात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः। नाम तत्र केनापि सह विरोधः भवति, तत्र बुद्धिः उक्तमेव अस्ति यत् कामासञ्जायते विश्रमं। नाम तत्र यदा कामना भवति तदा बुद्धिनाशात् प्रणश्यति इति अन्तिमे तदेव मम स्मरणे आगच्छति। तर्हि कथनस्य आशयः भारतीयज्ञानपरम्परायां योगस्य आवश्यकता विद्यते। तथैव च योगं कृत्वा वयं न केवलं शारीरिकं मानसिकं स्वास्थ्यमपि कर्तुं शक्नुमः, इतोपि बौद्धिकस्तरे सामाजिके स्तरेपि वयं कर्तुं शक्नुमः इति अन्तिमरूपेण केवलम् अहं वदामि। बौद्धिकविकासाय, आत्मविकासाय, चारित्रिकविकासाय च योगस्य आवश्यकता विद्यते। भारतीयज्ञानपरम्परायां मम कृते समयं दत्तवन्तः अतः धन्यवादाः। प्रणमामि। नमो नमः।